श्री महालक्ष्मी अष्टकस्तोत्र नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्वदुष्ट सर्वदुष्टभयङ्करि सर्वदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिने मन्त्रमृते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्तिमहेश्वरी योगजे योगजययोगशम्भुते महालक्ष्मी नमस्तु ते स्थूलसूक्ष्ममहारौद्रे महापाप महा महापापहरे देवी महालक्ष्मी नमस्तु ते पद्मासनस्थिते परब्रह्म परब्रह्मस्वरूपिणि परमेशे जगन्मात महालक्ष्मी नमस्तु ते श्ेतांबरा नाना थे नानालंकार भूषिते जगत्स्थि जगन्मातर महालक्ष्मी नमोस्तुते महालक्ष्मक स्त्रोत्र पठे भक्तिमा नर्विद्धिम्वापनों रज्ज प्राप्नोति सर्वदा एक काले पठे नि महापाप विनाशन दिवकाल य पठे निनधन्यसमता शत्री कालम यटे निशत्रुविनाशन महालक्ष्मीर्भव निसन्ना वरदाशुभा नमस्ते स्त महामे श्रीपीठे सुरपूजि शंखचक्रगता हते महालक्ष्मी ते। नमस्ते नमस्ते गरुडारूढ़े कोलासूर भयंकरी सर्वपाप हरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे भयंकरी सर्वदुःख हरे देवी महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे मुक्ति प्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते देवी अद्य शक्ति महेश्वरी योग जे योगुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते स्थिते देवी पर स्वरूपिनी परमेशी जगन्मातर महालक्ष्मी नमस्त धरे देवी नालकारभूषि ना जगत्स्थि जगन्मात महालक्ष्मी नमस्तुते महालक्ष्मीष्टक स्त्रोत्र य पठे भक्तिमा नर मवाप्नोति वापनोतिज्यम प्राप्नोति सर्वदा एक काले पठे नित महापाप विनाशनम य पठे नित्यम धनधन्यसमन्विता तैकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं यं प्रसन्नावरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करी सर्वपाप हरे देवी महालक्ष्मी नमोस्तुते ते सर्वज्ञे सर्ववर्दे सर्वदुष्ट भयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मंत्रमते सदा देवी महालक्ष्मी नमोस्तु दे। दे देवी आद्यशक्ति महेश्वरी योग जे महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते दे। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरा सर्वसिद्धि मवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापाप विनाशनम द्विकालं यः पठे नित्यं धनधान्य समन्वितः त्रिकालं पठे नित्यं महाशत्रु विनाशनम महालक्ष्मीर् ववे नित्यं प्रसन्ना वरदा शुभा नमस्तेस्तु महामाये श्रीपीठे सुरपूजि शंखचक्रगदस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढ़े सर्व पाप हरे देवी महालक्ष्मी नमस्त सर्वदुष्ट सर्व भयंकरी सर्वदुःख हरे देवी, महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवी, भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते अद्यन्तरहिते देवि महेश्वरी योगजे योगसम्पुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महापाप महा हरे देवी महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मात महालक्ष्मी नमस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमस्तु ते महालक्ष्मीष्टकम् स्तोत्रम् यः पटेत् भक्तिमान नरः सर्वसिद्धिं मवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेत् नित्यं महापापविनाशनम् द्विकालं यः पठेत् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेत् नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवेत् नित्यं प्रसन्ना वरदा शुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःखहरे देवि महालक्ष्मी नमोस्तु ते दे। सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते दे। आद्यन्तरहिते देवि आद्यशक्ति महेश्वरी योगजययोगशम्भुते महालक्ष्मी नमस्तु ते महाशक्ति महा महा महोदरे महापापहरे देवी महालक्ष्मी नमस्तु पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातळ महालक्ष्मी नमस्तु ते श्वेताम्बरधरे नानालकारभूषि जगत्स्थन्मात महालक्ष्मी नमोस्तुते महालक्ष्म्यष्टक स्त्रोत्र पठे भक्तिमा मवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापाप द्विकालं दिवकाल पठे नित्यम धनधन्य सन्वता श्रीकालं यः पठे नित्यं महाशत्रुविनाशिनं महालक्ष्मीर्भवे नित्यं प्रसन्ना प्रसन्नावरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपाप हरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवी महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते अद्यरिते देवी आद्यशक्ति महेश्वरी योग जे योगुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पदमासन स्थिते देवी परब्रह्म स्वरूपिणी परमेशे जगन्मातर् महालक्ष्मीनमस्तुते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मीनमस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वस्य धीमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धनधन्यसमन्विता त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं यं प्रसन्नावरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे महालक्ष्मी नमोस्तुते ते सर्वज्ञे सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिने मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते दे। आद्यन्तरहिते महेश्वरी योगजे योगजययोगशम्भुते महालक्ष्मी नमोस्तु ते महाशक्ति महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं य पठितभक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापाप विनाशनं द्विकालं यः पठे नित्यं धनधान्य समन्वितः त्रिकालं यः पठे नित्यं महाशत्रु विनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवि महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते अद्यरते दिवी आद्यशक्ति महेश्वरी योगचे योग, योग संपुते महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते पदमासन देवी पर परमेशे जगन्मातर् महालक्ष्मीनमस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमस्तु महालक्ष्मी ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद् भक्तिमान् नरः सर्वस्य धीमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धनधन्यसमन्विता त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते हस्ते महालक्ष्मी नमोऽस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपाप हरे महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मंत्रमें सदा देवी महालक्ष्मी नमोस्तु दे। दे देवी आद्यशक्ति महेश्वरी योग जे महालक्ष्मी नमोस्तुते स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते दे। पद्मासनस्थिते देवी, परब्रह्मस्वरूपिणी परमेशे जगन्मातर् महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोऽस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरा सर्विद्धिमोति राज्य प्राप्नोति सर्वदा एक काले पठे नि महापाप विनाशनम द्विकाल पठे नि धनधान्य समता त्रिकाल पठे नि महाशत्रु विनाशनम महालक्ष्मीर्भवे नि प्रसन्ना वरदाशुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवी, महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते अद्यन्तरहिते देवि अद्यशक्ति महेश्वरि योगचे योगसम्पुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्ति महापाप महा हरे देवी महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मात महालक्ष्मी नमस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमस्तु ते महालक्ष्म्यष्टकं स्तोत्रं यः पठेद्भक्तिमान् नरः सर्वस्य धीमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं महापापविनाशनं द्विकालं यः पठे नित्यं धनधन्यसमन्विता त्रिकालं यः पठे नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवे नित्यं प्रसन्ना वरदा शुभा नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगताहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासूरभयङ्करि सर्वपापहरे देवि महालक्ष्मी नमस्तु ते सर्वज्ञे सर्ववर्दे सर्वदुष्टभयङ्करि सर्वदुःखहरे हरे देवि महालक्ष्मी नमोस्तु ते देवी देवि प्रदायिनी मन्त्रमृते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आद्यशक्ति महेश्वरी योगजे योगशम्भुते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापाप हरे देवी महालक्ष्मी नमस्तु ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशे जगन्मातर् महालक्ष्मी नमस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोस्तु ते महालक्ष्मीष्टकम् स्तोत्रम् यः पठेत भक्तिमान नरः सर्वसिद्धिं मवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेति नित्यं महापापविनाशनम् द्विकालं यः पठेति नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेति नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भवै नित्यं प्रसन्ना वरदा शुभा